पवित्रं मंगलं वेद्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः तव राज इति ख्यातो वैष्णवान् विष्णुभूषकान् विघ्नेश्वरान् सर्वेषां सन्मुखत्वान् हमेशं भद्रान् देवान् नमस्वाकमन्नागहरन्नाशीर्षान् व्योमकेशान् सनातनान् सुगुणान् निर्गुणान् नित्यतृप्तान् निराश्रयान् लोकस्त्रयान् चतुष्षष्टिकलामयान् रूप्यसामरूपिणान् मलकासुरवन्दनान् दैत्यमदनान् कामदान् कमलेश्वरान् कल्पवृक्षान् विभूतिदां सत्तापचत्रं श्लोक भयङ्करां लोकान्तरान् धात्रान् संस्कृतमहारुद्रान् महामायन्द्रप्रदां सकलां पद्मनाभपद्माक्षं पद्मोक्तां सकाञ्चपुस्तकं ज्ञानमुद्रापरायणं विद्यां कामरूपान् महाश्रयान् महामालिन्यान् महाभोगान् महाविजयं महाभागं महस्वान् दिव्यांगान् प्रबन्धितां महालक्ष्मी महाकारा महाभाषा महामुषान् वेदान् हिमलान् विश्वान् सिद्धिं मालान् वैष्णव्यान् चन्द्रिकान् ब्राह्म्यान् ब्रह्मज्ञानै साधनान् सौदामिन्यान् सुदामुत्यान् सुभद्रान् सुरपुस्तान् सुभासन् सुनासान् निरन्त्रान् पद्मलोचनान् विद्यारूपान् विशालाक्षं ब्रह्मजान् महाफलान् त्रैमूर्त्यान् प्रकारज्ञानान् मन्त्रज्ञानान् सुभासुप्रमदिन्यान् सुरात्मिकान् महारक्तबीजनहान् त्रैमचामुण्डान् मम्मिकां नवग्रहाणान् दोमलोचनमद्रान् ममकेश्वरान् नारायणान् माधवान् गोविंदान् कृष्णान् मत्सोत्रान् श्रीक्रमान् वामनान् श्रीधरान् ऋषिकेशान् पद्मनाभान् दामोदरान् संकर्षणान् अरुदान् पुरुषोत्तमान् दक्षिणान् नरसिंहान् उचितान् जनार्दनान् वेन्द्रान् हरे नमः श्री कल्याण वेंकटेश्वर स्वामी देवताभ्यं दशोत्तरशतनामावళి पूजां समर्पयामि ओम वेदाहमेतं पुरुषं महन्तं आदित्यवर्णं तमसस्तु पारे వెంకటేశ్వరాయ శ్రీనివాసాయ మంగళం ఏడుకొండలవాడ వెంకటరమణ గోవింద